इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। नेपालस्य प्रधानमन्त्री केपी शर्मा ओली इत्येषः सामाजिक सञ्जाल प्रतिषेध प्रकरणे विरोध प्रदर्शनानन्तरं स्वपदात् त्यागपत्रं प्रायच्छत्। भारत सर्वकारः नेपाले सामान्य स्थितिं यावत् भारतीय नागरिकान् नेपालस्य यात्रां न कर्तुं सञ्चेतनां प्रायच्छत्। प्रधानमन्त्रिणा पञ्जाब हिमाचल प्रदेशयोः जलाप्लावस्य समीक्षा कृता। 1600 कोटिरूप्यकाणां साहाय्यराशि च उद्घोषिता। अपि च उपराष्ट्रपति निर्वाचनाय मतदान प्रक्रिया सम्पन्ना जाता। सम्प्रति मतानां गणना प्रवर्तते। नेपालस्य प्रधानमन्त्री केपी शर्मा ओली इत्येषः स्वपदात् त्यागपत्रं प्रायच्छत्। यदा शतशः प्रदर्शनकारिणः तस्य कार्यालयं प्रविश्य सर्वकारं विरुध्य उद्घोषणं कृतवन्तः तदा ओलीवर्यस्य त्यागपत्रं समागतम्। सामाजिक सञ्जाल माध्यमेषु सर्वकारस्य प्रतिबन्धं विरुध्य विरोध प्रदर्शनानां समये जातानां मृत्यूनाम् उत्तरदायित्वं सुनिश्चितं कुर्वन्तः विरोधिनः बालकोट क्षेत्रे ओलीवर्यस्य व्यक्तिगत निवासं भस्मीभूतं कृतवन्तः। युवान्दोलनकारिणः काठमाण्डु उपत्यकायाम् अन्येषु मण्डलेषु च राजनैतिक नेतृणां मन्त्रिणां निवासस्थानानि लक्ष्यीकृत्य शिलाप्रहारं कृत्वा सम्पत्तिम् अज्वालयन्। ललितपुरे सञ्चार सूचना तन्त्रज्ञानमन्त्रिणः पृथ्वी सुब्बा गुरुंग इत्यस्य गृहम् अपि प्रदर्शनकारिणः भस्मीभूतं कृतवन्तः। उपप्रधानमन्त्रिणः वित्तमन्त्रिणः च विष्णु पौडेलवर्यस्य भाई सेपति इत्यत्र अपि प्रदर्शनकारिणः शिलाप्रहारं कृतवन्तः। पूर्वगृहमन्त्रिणः रमेश लेखकः इत्यस्य गृहे अपि आक्रमणं सञ्जातम्। यः त्यागपत्रं दत्तवान्। प्रदर्शनकारिणः पूर्वप्रधानमन्त्रिणः नेपाली कांग्रेस अध्यक्षस्य च शेरबहादुर देउवा इत्यस्य बुधनीलकण्ठ गृहं प्रति अगच्छन्, परञ्च तेषां प्रवेशं तत्र निषिद्धम्। सीपीएन इत्यस्य अध्यक्षस्य पूर्वप्रधानमन्त्रिणः विपक्षस्य मुख्यनेतुः च पुष्पकमलदहाल इत्यस्य खुमाल्तार निवासे प्रदर्शनकारिभिः शिलाप्रहारः कृतः। काठमाण्डु ललितपुर भक्तपुर जनपदानां विभिन्नेषु क्षेत्रेषु अधिकारिणः कर्फ्यू इति निषेधाज्ञाम् अपि प्रख्यापितवन्तः। सर्वकार विरुद्ध प्रदर्शनानां मध्ये काठमाण्डु नगरस्य विमानस्थात्रं पिनद्धम्। एयर इंडिया, इंडिगो चेत्यादिभिः सह अनेकाः विमानयात्रा सेवा प्रदातृ दिल्ली काठमाण्डु नगरयोः मध्ये स्वकीयाः विमानयात्रासेवाः निषिद्धाः। एयर इंडिया इत्यनेन एकस्मिन् वक्तव्ये प्रोक्तं यत् वर्तमान परिस्थितिम् अवलोक्य दिल्ली काठमाण्डु नगरयोः मध्ये प्रवर्तमानाः विमानयात्रासेवाः अद्य यावत् निषिद्धाः। इंडिगो इत्यनेन अपि समाना एव घोषणा कृता अस्ति। काठमाण्डुं प्रति गम्यमानानि विमानानि साम्प्रतं स्थगितानि सन्ति। संस्थानेन प्रभाविताः यात्रिणः परामृष्टाः यत् ते यात्रां पुनर्निर्धारितं कर्तुं आधिकारिक वेबफलके रिफंड इत्यस्य आवेदनं कुर्युः। प्रधानमन्त्रिणा नरेन्द्रमोदिना हिमाचल प्रदेशस्य जलाप्लाव प्रभावित क्षेत्राणां समीक्षा कृता। प्राकृतिक आपत् प्रभावित जनैः सह स्थातुं केन्द्रस्य प्रतिबद्धता पुष्टीकृता। हिमाचल प्रदेशे स्वकीयायाः यात्रायाः आरम्भं कुर्वन् प्रधानमन्त्री भीषण वृष्टिपातेन भूस्खलनेन च जातायाः हानेः आकलनं कृतवान्। स हिमाचल प्रदेशस्य शीर्षाधिकारिभिः सह समीक्षोपवेशनं च कृत्वा प्रवर्तमानानां साहाय्योद्धारकार्याणां समीक्षाम् अकरोत्। सहैव प्रधानमन्त्री जलप्लावेन पीडितैः जनैः एनडीआरएफ एसडीआरएफ इत्यनयोः साहाय्योद्धारकार्य कुर्वद्भिः च सह संवादम् अकरोत्। अनन्तरं सः पञ्जाबे जलाप्लव प्रभावित क्षेत्राणां वायु सर्वेक्षणं करिष्यति। प्रधानमन्त्री मोदीवर्यः जलप्लावस्य स्थितिं विज्ञातुं पञ्जाबस्य पठानकोट नगरं सम्प्राप्तवान्। पञ्जाबस्य शीर्षाधिकारिभिः सह समीक्षोपवेशनं च कृतवान्। प्रधानमन्त्रिणा पञ्जाबस्य जलाप्लावित पीडितेभ्यः साहाय्यतायै 1600 कोटिरूप्यकाणां साहाय्यराशि समुद्घोषिता। उपराष्ट्रपति निर्वाचनाय मतदान प्रक्रिया अधुना एव सम्पन्ना सञ्जाता। मतदानं प्रातः 10 वादनतः समारभ्य सायं 5 वादनं यावत् प्रवर्तितम्। मतानां गणना अधुना प्रवर्तते।
उपराष्ट्रपति निर्वाचनाय निर्वाचनद्वन्द्वः एनडीए दलस्य प्रत्याशिनः महाराष्ट्रस्य राज्यपालः सीपी राधाकृष्णन् इत्यस्य इंडिया दलस्य प्रत्याशिनः उच्चतम न्यायालयस्य पूर्वन्यायाधीशः बी सुदर्शन रेड्डी इत्यस्य च मध्ये अस्ति। संसदः द्वयोः सदनयोः सदस्यैः भारतस्य अग्रिमाय उपराष्ट्रपति निर्वाचनाय मतदानं कृतम्। प्रधानमन्त्री नरेन्द्रमोदीवर्यः मतदातृषु प्रथमः एव सदस्यः आसीत्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। श्वः रशियादेशे आरभ्यमानस्य बहुपक्षीय संयुक्त सैन्य अभ्यासे ZAPAD 2025 इत्यस्मिन् भागं ग्रहीतुं भारतीय सशस्त्र बलस्य एकं दलम् अद्य रूसं प्रति प्रस्थितम्। 7 दिवसीयस्य अस्य अभ्यासस्य उद्देश्यं सैन्य सहयोगं वर्धयितुं अन्तर्सक्रियतां वर्धयितुं सहभागिसेनाभ्यः पारम्परिक युद्धक्षेत्रे तथा आतंक प्रतिरोधक क्षेत्रेषु तन्त्राणां तन्त्रप्रक्रियाणां च आदानप्रदानाय मञ्चं प्रदातुमस्ति। एकस्मिन् वक्तव्ये रक्षामन्त्रालयेन सूचितं यत् भारतीय सेनायाः दलस्य नेतृत्वं कुमाऊं रेजिमेंट इत्यस्य सैन्यबलस्य अन्य सशस्त्र सेवानां च सैनिकाः करिष्यन्ति। इसरो इत्यस्य अध्यक्षः वी नारायण इत्येषः प्रोक्तवान् यत् सिन्दूराभियानस्य अवधौ सर्वैरपि भारतीय उपग्रहैः 24 होरासु कार्यं कृतम्, आवश्यकतायाः च यथासम्भवं पूरिताः। नवदिल्ल्याम् एकं कार्यक्रमं सम्बोधयन् श्रीनारायणन् वर्यः प्रकाशितवान् यत् कथं इसरो इत्यनेन भारतस्य तान्त्रिकी पक्षं सुदृढीकृत्य स्थानीयकरणं प्रौद्योगिक्याः हस्तान्तरणं च वर्धते, अपि च देशं वैश्विक अंतरिक्ष नेतृरूपेण स्थापितं कर्तुम् अंतरिक्षोद्यमितां च प्रचाल्यते। In the last talk, you would have heard General talking about this little bit, and Sindoor operation, our satellites, I cannot talk too much, but I want to tell all satellites were working 24/7 perfectly. It was working and enabling the requirement. कार्यक्रमं सम्बोधयन् सेनाप्रमुखः जनरल उपेन्द्र द्विवेदीवर्यः प्रकाशितवान् यत् कथं भारतस्य सशस्त्रबलानि सुरक्षां राष्ट्रियात्मनिर्भरतां च वर्धयन्ति। स्वदेशस्य रक्षोत्पादनं, निर्यातः, नवाचारः इत्येतेषां माध्यमेन विकासोन्मुखं भवन्ति। दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता अद्य प्रोक्तवती यत् यमुना नद्याः जलस्तरस्य अपचित्यानन्तरं दिल्ली सर्वकारः जनानां स्वकीयेषु गृहेषु पुनर्वासं कारयितुं सर्वाः आवश्यकाः सुविधाः प्रदास्यति। नवदिल्ल्यां प्रसारमाध्यमैः सह वार्तां कुर्वती दिल्ल्याः मुख्यमन्त्री प्रोक्तवती यत् ये कृषकाः हानिं सम्मुखीकृतवन्तः तेभ्यः साहाय्योद्धार राशिः प्रदास्यते। सा प्रोक्तवती यत् दिल्ली सर्वकारः जनानां सहायतायै सर्वाः आवश्यक्यः व्यवस्थाः सज्जाः च कर्तुं प्रतिबद्धः अस्ति। विदेशमन्त्री डॉ एस जयशंकरः अद्य तृतीयस्य ग्लोबल साउथ यंग डिप्लोमैट्स फोरम इत्यस्य प्रतिभागिभिः सह संवादम् अकरोत्। एकस्मिन् सञ्जालीय सन्देशे डॉ जयशंकरेण तयोः भावनैक्ययोः विषये प्रतिपादितं याभ्यां वैश्विक दक्षिणलक्ष्याणि अग्रे वर्ध्यन्ते। विदेश प्रकरणस्य मन्त्री डॉ एस जयशंकरः अद्य आमन्त्रिते एकस्मिन् सेवावसान समारोहे मैक्सिकन राजदूतेन फेडरिको सलास इत्यनेन सह मेलनं कृतवान्। डॉ जयशंकरेण एकस्मिन् सञ्जालीय सन्देशे प्रोक्तं यत् सः भारत मैक्सिको देशयोः मध्ये सम्बन्धान् सुदृढं कर्तुं श्री सालास वर्यस्य योगदानं प्रशंसितवान्। डॉ जयशंकरेण मैक्सिकन राजदूतवर्याय भविष्यस्य कुशल प्रयासेभ्यः शुभकामनाः अपि प्रदत्ताः। इस्राएल देशस्य सेनया गाजा नगरस्य सर्वान् निवासिनः यथाशीघ्रं नगरात् अन्यत्र गन्तुम् आदेशः प्रदत्तः अस्ति। यतो हि सेना अस्मिन् क्षेत्रे भीषणबलेन सह कार्यसम्पादनस्य योजनां रचयति। इस्राएल देशस्य रक्षाबलानाम् अरबी भाषा प्रवक्ता गाजा नगरस्य प्रतिवेशि क्षेत्रेषु अवस्थितान् नागरिकान् सुरक्षितक्षेत्राणि प्रति स्थानान्तरितं भवितुम् आग्रहम् अकरोत्। अनेकैः विश्वनेतृभिः अस्याः योजनायाः निन्दा कृता अस्ति।
संयुक्तराष्ट्रेण अपि सञ्चेतना प्रदत्ता अस्ति यत् अनया योजनया बृहद्रूपेण अधिकाधिकानां नागरिकाणां विस्थापनं मृत्युः च भविष्यति इति वार्ताः।